नमस्ते, इदानीम् अहम् एम्बि व्याली इति स्थाने अस्मि। लोणावला समीपे सहारा ग्रूप् इति संस्थायाः एम्बि व्याली सिटि इति स्थाने अस्मि। अत्र कार्यालयस्य कार्यार्थम् अहम् आगतवान् अत्र ह्यः रात्रौ। बृहत् स्थानमेव, लोणावला स्थानतः प्रायशः 16 किलोमीटर् दूरे अस्ति एम्बि व्याली सिटि। 1990-1990 आरम्भः जातः, 1919 वर्षे इति निर्माणम् अभवत् इति अत्र जनाः उक्तवन्तः। 10,000 प्लस् एकर्, 10,000+ एकर् अत्र विस्तीर्णः अस्ति एव। बहु किमपि अस्ति अत्र, अद्य तु महती वृष्टिः अस्ति, अतः अधिकम् अहं न बहिः गत्वा चलनचित्रीकरणमुद्रणं कर्तुं न शक्तवान्। मम सुहृदः एव सन्तोषेन सह एव अहम् अत्र आगतवान्। सन्तोष, नमस्ते। नमस्ते, कथमस्ति? हौ आर् यु? हौ डु यु फैण्ड् दिस् प्लेस्? प्लेस् मराठीभाषायां वदतु। अस्माकं चानल् मध्ये भारतीयभाषा उपयोगः करणीया इति नियमः अस्ति, अतः आङ्ग्लभाषा उपयोगं न्यूनं करणीयं। मराठीभाषायां वदतु। सुन्दरवातावरणं है लोणावळ्याचा आणि एम्बि व्हॅलीचा, खूप सुंदर अनुभव इथे येत आहे आणि वातावरणाचा आनंद हा सगळ्यांनी घ्यावा अशी सगळ्यांना विनंती आहे। भरपूर पाऊस आहे, किंचित उच्चही वक्तव्य, इथे भरपूर पाऊस होत आहे, अत्यंत जोराचा पाऊस आहे आणि वातावरण खूपच आल्हाददायक आहे। आणि लोणावळा काय असतं हे नक्की तिथं आल्यावरती सगळ्यांना जाणवू शकेल असं वाटतंय। आणि एक खूप नितांत सुंदर अनुभव इथे आहे। अस्तु, धन्यवाद महोदय। अत्र व्यू पॉइंट इति स्थानमस्ति। प्रातःकाले इदानीं 6:30 एव, अद्य 24,000+ आगस्ट् मासस्य 9th दिनाङ्कः एव। वृष्टिः अधिकमेव, अतः बहिः गन्तुं शक्नोमि एव। अत्र दूरे डेम् इति अस्ति, किन्तु तत्र अहं गन्तुं प्रयासं करिष्यामि। इदानीं तु अहं चिन्तयामि गमनं किञ्चित् क्लिष्टमेव। एम्बेवेली इति स्थानतः इतोपि कानिचन दृश्यानि पश्यतु। इट् इस् रेनिङ्ग्, सो ऐ एम् नाट् एबल् टु, मै डिग्रीस् आफ़् फ्रीडम् इस् कर्टेल्ड् रैट् नौ, ऐ एम् नाट् एबल् टु गो फार्, बट् इट्स् एब्सल्यूट्लि स्टाण्डिङ्ग् व्यूस्, बहु सुन्दर दृश्यानि एव। अत्र दूरे डेम् अस्ति, डेम् अप्स्ट्रीम् स्थानमेव इदानीम् अत्र अहं यत्र अहम् इदानीं स्थितः अस्मि। दूरे डेम् पश्यतु, महती वृष्टिः इति न, किन्तु वृष्टिः तु अस्ति एव। अत्र दूरे डेम् अस्ति, पश्यतु वेल्कम् टु द एम्बि व्याली सिटि इति लिखितम् अत्र, वैल् एन्जायिङ्ग् द ब्रेथ् टेकिङ्ग् 360° व्यूस् आफ़् द हिली टेरेन् इन् द सह्याद्रि हिल्स् आफ़् द वेस्टर्न् घाट्स्, वि रिक्वेस्ट् आल् रेसिडेण्ट्स् अण्ड् विसिटर्स् टु ट्रीड् वित् काशन् बियाण्ड् दिस् एरिया, द टेरेन् केन् बि चालेञ्जिङ्ग्,
especially during the monsoon season. Average rainfall annually is 160 inches, 40 centimeters from June to September. Bahu samyak sthanameva. Bahu samyak riti atra te develop kritavantaha etasya sthanam. Prakriti ramaniya bhangi asti, sundarada asti. Mama suhurdaha santoshaha idanim tatya karyanena agachati eva. तेन सह सह एव मम अत्र विनोदयात्रा इति अहं वक्तुं शक्नोमि. सन्तोष इस् हियर्. नमस्ते. हौ इस् द एक्स्पीरियन्स् सन्तोष? कथमस्ति? वृष्टिकारणेन वि आर् नाट् एबल् टु गो औट् बिकास् आफ् द रेन्स्. इट्स् हेवली रेनिङ्ग् एण्ड् यु केन् सी इट् इन् द पिक्चर् हियर्. अम्बिवली इति स्थानस्य प्रवेशद्वारं यदि वयं पारयामः तदनन्तरं बृहत् भारत मातुः प्रतिमा अस्ति. बहु सम्यक् एव ते अत्र तस्य निर्माणं कृतवन्तः. अत्र अग्रे पश्यतु, एम्बी व्याली इति लिखितमेव. द्रष्टुं शक्नोति वा न शक्नोति इति अहं न जानामि. आम्, एम्बी व्याली सिटि इति अत्र लिखितमेव. तत्रैव मुख्यप्रवेशकवाटः. अत्र भारत अत्र आनरबल् श्री सहस्रीजी, ऐ वेल्कम् यू टु द फस्ट् प्लान्ड् हिल् सिटि आफ् इण्डिपेण्डेण्ट् इण्डिया इति. सुब्रतो राय् इति एतस्य नाम. वर्षद्वयपूर्वं वा तस्य मृत्युः अभवत् एव तस्य अस्वास्थ्यकारणेन. किन्तु तस्य सहारा इति कम्पनी अपि किञ्चित् अर्थ न्यूनताकारणेन किञ्चित् तस्य प्रभावः अपि न्यूनः अभवत् इति अहं चिन्तयामि. इत्युक्ते दे वेर् इन् टु डीप् फिनान्शियल् डिफिकल्टीस् इन् द कम्पनी. Even this property right now, as I understand, is in the receiver has been appointed by the court, and the CEO and the management team is running it, but the complete accounts need to be submitted to the receiver is what I am told. And Dr. Subrata Roy, Sahara Group's chairman, was also very, very politically connected, but I think something went wrong and he later on became sick for long years. He was under house arrest and he passed away. His entire family has moved to London from Bharat. So they don't live here, and they are fighting a court case to get all their properties back. And it's not been a great story. At once of 1999, when they started it, the Sahara Group was at its peak. They had their own airline, and then the Jet Airways Group then bought over the Sahara, and then it became a bigger airline. And then today, even Naresh Goyal of Jet Airways, everybody, they are all into financial trouble. They had wrong connections. I'm not so sure what they tell us. Even Naresh Goyal and company even had connections with Dawood Ibrahim and the terrorist mafia. So that started with the downfall, and today Naresh Goyal is also fighting the case and he's also in jail. And but these were all the big businessmen of yesteryears. Pashyatu Bharat Matuh Chitram Usamyakeva Simhaha Visanti Atra Atra Uparitaha. अहं किञ्चित् ऐ टेक् सम् वीडियोस् फ्रम् द टाप् आफ् दिस् प्लेस्. अत्र भारतस्य ध्वजमस्ति. मम सुहृद एव सन्तोषः, तस्य कार्यानेनैव अहम् आगतवान् अत्र. मार्गमध्ये पश्यतु, अत्र नदी अस्ति. बहु सुन्दरस्थानमेव. पूर्वमपि उक्तवान् 10,000 acres इति एतस्य स्थानस्य विस्तीर्णः. अग्रे डेम् अस्ति, अम्बावने डेम् इति अहं चिन्तयामि. तस्य नाम अहं विस्मृतवान् किन्तु तत्र लिखितमेव. बहु सम्यक्, बहु सुन्दरमेव. वृष्टिः कारणेन अत्र इतोपि अधिका सुन्दरता अस्ति इति अहं चिन्तयामि.
समीपे अदुरि डेम् समीपे गच्छन् अस्ति. एतावती सुन्दरता पुनः अहं वदामि एम्बिवेली इति स्थानमेव बहु सुन्दरम्. इदानीम् अहं कार् यानतः बहिः आगतवान्. अत्र डेम् समीपे आगतवान्. वृष्टिः न्यूनः अभवत् तदेव कारणेनैव. अत्र डेम् किञ्चित् विवरणं ते अत्र अम्बावने डेम् एव अहं पूर्वमेव उक्तवान्. अम्बावने डेम् इति एम्बिवलि नियर् अम्बावने विलेज् लोणावाला तालूका मुल्शि डिस्ट्रिक्ट् पुणे रिवर् नल्ला इन् मुल्लासबासिन् कैचमेंट एरिया 19.494 स्क्वायर् किलोमीटर् River bed level 100.77 meters, length of spillway 122 meters, height of dam 38 meters, length of dam 290 meters, live storage capacity is 8.5 million metric cube, gross storage capacity is a little more than that, 8.575 million metric cube. Absolutely stunning view of the dam from here. This is the upstream area of the dam, and they have written that vehicles are not allowed to stop on the side of this dam, but we have taken the chance because there is nobody here right now to stop us. Absolutely stunning, absolutely stunning. This is the first time I am coming to Ambivalley. Purvam kadapi na agatavan aham atah amakriti abhi nutana anubhava eva, nutana anubhava eva. अत्र विद्युत् समस्या आसीत् इतः पूर्वम्. इदानीं तु अत्र ते सर्वं प्रकाशपूरितमस्ति. इदानीम् अत्र पूर्वम् अहं यस्मिन् समये दर्शितवान् तस्मिन् समये अत्र विद्युत् इदानीं विद्युतिः पुनः गतः एव. एतादृशम् अस्ति अत्र वृष्टिकारणेनैव पुनः प्रकाशपूरितम् अभवत्. अतः अहं झटति एव एतस्य चलनचित्रीकरणं करिष्यामि. पुनः वृष्टिः गतः इति अहं चिन्तयामि. मध्ये मध्ये आगच्छति, मध्ये मध्ये निर्गच्छति अपि. अत्र बहु किमपि अस्ति एव. अत्र सङ्गीतवाद्य उपकरणानि सन्ति. अत्र अत्र वर्चुवल् रियालिटि गेम् ज़ोन् इति अस्ति. बहु किमपि अस्ति किन्तु समयः आवश्यकः तावदेव. वर्चुवल् रियालिटि गेम् ज़ोन् अस्ति, लैफ् स्किल् रूम्, मेडिटेशन् रूम्, योगा रूम्, केफे अस्ति. अत्र प्रातःकालस्य प्रातराशरं खादितुं जनाः आगच्छन्ति एव. अहमपि किञ्चित् समयानन्तरम् आगमिष्यामि. इदानीं तु सार्धषड्वादनमेव. अत्र वृष्टिकारणेन ते सर्वम् अत्र आवरणं कृतवन्तः पश्यतु. अतः नो चेत् अत्र जलं भवनस्य अन्तः आगच्छति. बहु प्रायशः अत्र पञ्चशतं प्रकोष्ठाः
सन्ति एव, यत्र आगत्य जनाः निवसन्ति. मीटिङ्ग्स्, इन्सेन्टिव्स्, कान्फरेन्स् एण्ड् ईवेण्ट्स्, मैस् ईवेण्ट्स्. अतः बहवः एतादृशं थामस् कुक्, तदनन्तरं सीता ट्रावेल्स्, ते सर्वे अत्र कान्फरेन्सस् कार्पोरेट् जनाः आगत्य कान्फरेन्स् कुर्वन्तः सन्ति. अहमपि मम 40-50 सहकार्यकर्तृभिः सह आगतवान् अत्र. तैः सह अत्र कान्फरेन्स् अभवत्. ह्यः मम भाषणमपि अभवत् लीडर्शिप् इति विषये. तत् कृत्वा अहम् अद्य इतः निर्गच्छामि. अत्र अम्बिवलि मध्ये एव अत्र इदानीम् अहं सन्तोष् महोदयेन सह यानम् उपयुज्य गच्छन् अस्मि. वृष्टिकारणेन किञ्चित् दर्शनक्लिष्टता अस्ति एव. अत्र एकं डेम् अत्र तलापः अस्ति, नदी अस्ति इति अहं चिन्तयामि. किन्तु वृष्टिकारणेन सर्वं सम्यक् रीत्या द्रष्टुं न शक्नोमि. अहं किञ्चित् पश्यतु, अहं दर्शयामि इदानीं. पश्यतु कियत् सुन्दरमस्ति स्थानमिति. एम् बि वेली सिटि मध्ये एव बृहत् स्थानमेव. अहं पूर्वमपि उक्तवान् 10,000 एकर्स् इति विस्तीर्णः अस्ति एव अत्र. सन्तोष् महोदय, वैपर् किञ्चित् चालयतु. अहं स्पष्टता भवति वैपर् यदि वृष्टिः अत्र अधिकमेव. अम्बावनि डेम् इति एतस्य स्थानस्य नाममेव. पश्यतु, अहं इतः दूरतः अहम् इदानीं दर्शयन् अस्मि.